श्री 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 शंकराचार्य विरचित राघवाष्टकम्। राघवं करुणाकरं मुनिसेवितं सुरवन्दितं जानकीवदनारविन्ददिवाकरं गुणभाजनं वालिसूनुहितैषिणं हनुमत्प्रियं कमलेक्षणं यातुधानभयङ्करं प्रणमामि राघवकुञ्जरम्। मैथिलीकुचभूषणामलनीलमौक्तिकमीश्वरं रावणानुजपालनं रघुपुङ्गवं मम दैवतं नागरीवनिताननाम्बुज बोधनीयकलेवरं सूर्यवंशविवर्धनं प्रणमामि राघवकुञ्जरम्। हेमकुण्डलमण्डितामलकण्ठदेशमरिन्दमं शातकुम्भमयूरनेत्रविभूषणेन विभूषितं चारुनूपुरहारकौस्तुभकर्णभूषणभूषितं भानुवंशविवर्धनं प्रणमामि राघवकुञ्जरम्। दण्डकाख्यवने रतामरसिद्धयोगिगणाश्रयं शिष्टपालनतत्परं धृतिशालिपार्थकृतस्तुतिं कुम्भकर्णभुजाभुजङ्गनिकर्तने सुविशारदं लक्ष्मणानुजवत्सलं प्रणमामि राघवकुञ्जरम्। देवकीकरवीरजातिसुगन्धिमाल्यसुशोभितं श्रीधरं मिथिलात्मजाकुचकुङ्कुमारुणवक्षणं देवदेवमशेषभूतमनोहरं जगतां पतिं दानभूतभयावहं प्रणमामि राघवकुञ्जरम्। यागदानसमाधिपादिकर्मकरैर्द्विजैः वेदपारगतैरहर्निशमादरेण सुपूजितं ताटकावधहेतुमङ्गदतातवालि निषूदनं पैतृकोधितपालकं प्रणमामि राघवकुञ्जरम्। लीलया करदूषणादिनिशाचरासु विनाशनं रावणान्तकमच्युतं हरियूधकोटिगणाश्रयं नीरजाननमम्बुजाङ्घ्रियुगं हरिं भुवनाश्रयं देवकार्यविचक्षणं प्रणमामि राघवकुञ्जरम्। कौशिकेन सुशिक्षितास्त्रकलापमायत लोचनं चारुहासमनादबन्धुमशेषलोकनिवासिनं वासवादिसुरारिरावण शासनं च पराङ्गतिं नीलमेघनिभाकृतिं प्रणमामि राघवकुञ्जरम्। राघवाष्टकमिष्टसिद्धिदमच्युताश्रय साधकं भुक्तिमुक्तिफलप्रदं धनधान्यसिद्धिविवर्धनं रामचन्द्रकृपाकटाक्षदमादरेण सदा जपेत् रामचन्द्रपदाम्बुजद्वयसन्ततार्पितमानसः। राम राम नमोऽस्तु ते जय रामभद्र नमोऽस्तु ते रामचन्द्र नमोऽस्तु ते जय राघवाय नमोऽस्तु ते देवदेव नमोऽस्तु ते जय देवराज नमोऽस्तु ते। वासुदेव नमोऽस्तु ते जय वीर राम नमोऽस्तु ते। निगमशिरसि रत्नं नित्यमासक्तरत्नं निखिलसुहृतिरत्नं जानकीरूपरत्नं भुवनवलयरत्नं भूघृतामेकरत्नं प्रकृतिसुलभरत्नं मैथिलीप्राणरत्नं कनकरजतचक्रं भासुरारम्यचक्रं गिरिवरगुरुचक्रं केशवस्वामिचक्रम् असुरनिधनचक्रं कालदण्डाग्निचक्रं भवतु भवतु चक्रं बान्धवो विष्णुचक्रं बान्धवो विष्णुचक्रं बान्धवो विष्णुचक्रम्।